इदं मैत्री संस्कृता संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। भारतीय जनता पार्टी दलेन आसाम विधानसभा निर्वाचनाय स्वकीया 88 प्रत्याशिना प्रथमा सूची प्रकाशिता। मुख्यमंत्री डॉक्टर हिमंत बिस्वा शर्मा इत्येषः जालुकबारी निर्वाचन क्षेत्रात् प्रतिस्पर्धिष्यति। आसाम राज्यस्य 26,100 विधानसभा आसनेभ्यः मतदानं तावत् एप्रिल मासस्य 9 दिनाङ्के एकस्मिन्नेव चरणे भविष्यति। भाजपा दलेन केरल विधानसभा निर्वाचनाय अपि 39 प्रत्याशिनां द्वितीया सूची निस्सारिता। दलस्य पूर्व प्रदेशाध्यक्षः कुम्मनं राजशेखरन् इत्यसौ अरन्मुला क्षेत्रात् निर्वाचन द्वन्द्वे भागं भजिष्यति। अन्येषु प्रमुखेषु नामसु कासरगोडतः अश्विनी एम.एल, कोंगड़तः रेणु सुरेश, सहैव चंगनाशेरीतः बी राधाकृष्णन मेनन इत्येते प्रत्याशिनः सन्ति। नवदिल्ल्यां परह्यः आयोजितायां भाजपा केन्द्रीय निर्वाचन समित्याः मन्त्रणायाः एतेषां नाम्नाम् अनुमोदनं कृतम्। केरल राज्ये अपि आगामी मासस्य 9 दिनाङ्के एकस्मिन्नेव चरणे मतदानं भविष्यति। अत्रान्तरे नामाङ्कनस्य अन्तिमः दिवसः सोमवासरः वर्तते। अतः राज्ये निर्वाचन प्रचारः तीव्रगत्या प्रचलति। सर्वकारेण उद्घोषितं यत् पश्चिम एशियायाः साम्प्रतिक घटनाक्रमेण देशे परिवहनार्थं PNG तथा CNG इति द्वयोः 100% आपूर्तिः सुदृढीकृता। पेट्रोलियम मन्त्रालयस्य संयुक्त सचिवेन सुजाता शर्मया प्रोक्तं यत् विगत सप्ताहद्वये प्रायः 1.5 कौटुम्बिक व्यावसायिक संयोजनानि प्रदत्तानि। अपि च विगत 3 दिनेषु 650,000 उपभोक्ताराः PNG प्रणालिकां प्रति स्थानान्तरिताः अभवन्। तया सूचितं यत् 17 राज्यैः व्यावसायिक LPG इत्यस्य कृते आवंटन आदेशाः निर्गताः। आपूर्तिः च सर्वेषु राज्येषु केन्द्रशासित प्रदेशेषु च प्रचलति। केन्द्र सर्वकारेण राज्येभ्यः PNG सञ्जालस्य विस्ताराय सहयोगः प्रार्थितः। सहैव व्यावसायिक LPG इत्यस्य 10% आवंटनस्य प्रस्तावः उपस्थापितः। स अवदत् यत् सर्वकारेण राज्येभ्यः सञ्चयकरणं तथा च कृष्णविपणं रोद्धुं निर्देशाः प्रदत्ताः। यद्यपि LPG इत्यस्य उपलब्धता अद्यपि चिन्तायाः विषयः अस्ति, तथापि तया स्पष्टीकृतं यत् भण्डारस्य पूर्णतया समाप्तेः कोऽपि संकष्टः नास्ति इति। रक्षामन्त्री राजनाथ सिंहः आगामी वर्षेषु भारतं स्वदेशीय ड्रोन निर्माणस्य वैश्विक केन्द्रं विधातुं मिशन मोड इति विशिष्ट प्रणाल्या कार्यं कर्तुम् आह्वानं कृतवान्। राष्ट्रीय रक्षा उद्योग सम्मेलने भाषमाणः श्री सिंहः भूराजनीतिक अनिश्चिततायाः मध्ये रणनीतिक स्वायत्ततां सुदृढीकर्तुं रक्षा सज्जतां वर्धयितुं तथा च आत्मनिर्भरताम् अग्रे नेतुं सशक्तस्य ड्रोन परितन्त्रस्य निर्माणे बलं प्रदत्तवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः, उपराष्ट्रपति CP राधाकृष्णन वर्यः, प्रधानमंत्री नरेंद्र मोदी इत्येते चैत्र शुक्ल प्रतिपदः पावन संदर्भे ह्यः उगादी, गुडीपाडवा, चेटीचंद, नवरेह, साजिबू, चेरा ओबा प्रभृति पर्वणां देशवासिभ्यः ह्यः शुभकामनाः प्रदत्तवन्तः। तेलुगु नववर्षस्य उगादी उत्सवः सम्पूर्णे आन्ध्रप्रदेशे उत्साहेन आचर्यते। जनाः पारम्परिक विधिभिः नूतनवर्षस्य स्वागतं कृतवन्तः। पश्चिम एशियायां वर्धमाने अवसादे कतर देशस्य महत्वपूर्ण ऊर्जा आधारभूत संरचनायाम् आक्रमणस्य अनन्तरम् अमेरिका देशेन ईरान देशाय सञ्चेतना प्रदत्ता। राष्ट्रपतिः डोनाल्ड ट्रम्पः अवदत् यत् कतर देशोपरि ईरान कृतस्य प्रत्येक प्रहारस्य प्रत्युत्तरं वाशिंग्टन प्रबलतया प्रदास्यति। यदि एतादृशानि आक्रमणानि
पुनरपि भवन्ति तर्हि सः इरान् देशस्य साउथ पार्स् इति वातेन्धनक्षेत्रं वेदयितुं शक्नोति इति वार्ताः। धन्यवादाः।